भगवान् अनन्तः प्रीयदा भगवान् वासुदेवः शान्तिरस्तु ओम भगवान् संकर्षणः शान्तिरस्तु भगवान् प्रद्युम्नः शान्तिरस्तु ओम भगवान् अनिरुद्धः शान्तिरस्तु भगवान् पुरुषः शान्तिरस्तु भगवान् सत्यः शान्तिरस्तु भगवान् अनन्तः शान्तिरस्तु भगवान् अच्युतः शान्तिरस्तु शुद्धयेस्तु परो देवो वासुदेवोऽस्तु शुद्धये संकर्षणः शुद्धये दास्तु प्रद्युम्नश्चाचु शुद्धये पूर्वोक्त संकल्पितारिणः यजमानस्याः कर्मणः पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु कर्मणोऽस्तु यत्पुण्यं नक्षत्रं तद्धर्तुर्वीतोपविशं यथा वै सूर्य उदेति अधनक्षत्रं नैति यावत् तत्र सूर्यो गच्छेत् यज्जगण्यं पश्येत् तावत् पूर्वीर्यत्कार्ये स्यात् पूर्वोत्सर्गविदारिणः यजमानस्याः कर्मणः स्वस्तिं भवन्तो ब्रुवन्तो कर्मणे स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति कर्मणि स्वस्ति स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पूर्वोत्सर्गविदारिणः यजमानस्याः कर्मणः स्वस्तिं भवन्तो ब्रुवन्तो कर्मरुध्यतां रुद्यास्मः वैरणवसोपसत्या मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधात्मविशानुवर्धयन्तः सञ्जीवेव शरदः सवीराः ॐ भूः ॐ भुवः ॐ सुवः ॐ तच्छम्योरावृणीमहे धातुं यज्ञाय गातुं यज्ञपतये ह्रीः स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वन्धिकातुभेषणम् षण्णा अस्तु द्विपदे षण्चतुष्पदे ॐ शान्तिः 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 ॐ मदपुरुषोऽहमै नारायणो कामयत प्रजासृजेयेति नारायणात् प्राणो जायते मनस्सर्वेन्द्रियाणि च तं वायुर्ज्योतिरापपृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणाः प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रावसवानि च छन्दापुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रणीयन्ते ॐ अतनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः दिशश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्भूतं यच्च भव्यो निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यासः शुद्धदेव एको नारायणः न द्वितीयोऽस्ति कश्चित् एवं वेद सविष्णुरेव भवति एतद्यजुर्वेदशिरो योधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनवभ्रुवः सर्वमायुरेति विन्दते प्राजापत्यकं राजस्पोषं कौपत्यम् ततोऽमृतत्वमश्नुत इति य एवं वेद एतः सामवेदशिरो योधीते इत्युपनिषदो सहना भवतो सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 तच्छयोरावृणीमहे दातुं यज्ञाय धातुं यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 साधकस्तान् दर्पान् गृहीत्वा तान् करकोपरिविन्यस्य साक्षतमध्यपाद्यम् कनकमापार्श्वे विन्यस्य करकजलम् अर्घ्यजले सिञ्चन् अतकुम्भमुक्ताय लक्ष्मीं नृसिंहभगवान् की जय जय श्रीमन्नारायण यज्ञेन यज्ञमय दन्तदेवास्तानि धर्माणि प्रथमान्यासन्ते हनाकं महिमानस्य चन्ते यत्र पूर्वे साध्यासन्ति देवाः शोभनाब्दे क्षेमाय पुनरागमनाय च
ततः करकजलम् अर्घ्यजले सिञ्चन् ओम अदशान्तिरस्तु तथास्तु तुष्टिरस्तु तथास्तु पुष्टिरस्तु तथास्तु वृद्धिरस्तु तथास्तु अविघ्नमस्तु तथास्तु आयुष्यमस्तु तथास्तु धनधान्य समृद्धिरस्तु तथास्तु ईशान्यान्तर्हृदयनिरसनमस्तु तथास्तु आग्नेयामिप्रतिपदमस्तु तथास्तु सर्वदा सम्पदमस्तु तथास्तु सर्वदा शोभनमस्तु तथास्तु यजमानस्याः कौण्डिन्यासाभिवृद्धिरस्तु तथास्तु प्रधानवंशाभिवृद्धिरस्तु तथास्तु आरोग्यप्राप्तिरस्तु तथास्तु इष्टकामितार्थवृद्धिरस्तु तथास्तु गृहदेन दिनदिन अभिवृद्धिप्राप्तिरस्तु तथास्तु गृहेण वास्तुदोष नरदोष इष्टदोष सकलदोषपीडापरिहारोऽस्तु तथास्तु अखण्डलक्ष्मी देवता स्थिरयोग्यता सिद्धिरस्तु तथास्तु अप्राप्यलक्ष्मी प्राप्तिरस्तु तथास्तु स्थिरलक्ष्मी स्थिरयोग्यता सिद्धिरस्तु तथास्तु अतः अर्घ्यजलं करकोदकेन संयोज्य ओम शतधारं सहस्रधारमपरिधारं मच्छिद्रामणन्ताक्षय्यं परं पवित्रं भगवान् वासुदेवः पुनातो स्थानानि जयजानि सहस्रबाहुः वरेण्यनामा विददांसि नामा तेभ्यो मनस्ते मधुसूदनाय तत्राभिराणं परिरक्षयन्तं प्राच्यागाञ्जिदेवो वासुदेवो मार्जयदात् दक्षिणायां श्रीसङ्कर्षणो मार्जयेत उदीच्याञ्जिदेवो प्रद्युम्नो मार्जयदात् उदीच्याञ्जिदेवो अनिरुद्धो मार्जयदात् ऊर्ध्वायाञ्जिदेवो यज्ञसंवत्सरो गदाधरो मार्जयेतात् एतेभ्यः श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामेभ्यः स्वस्ति पुण्याः वाचनम् मन्त्रजपदक्षिणयुतमानस्य मनसोत्साहः अपरिमितं हिरण्यं तुभ्यं ज्ञानं सम्प्रददे नमः येन देवामन्त्रेण सम्भसंवारादान् संव्योक्ष्य ततः कौतुकदेवताभ्यो नमः कौतुकदेवता हिरण्यवर्णां सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महज्जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देयं गावश्वं पुरुषाणहम् स्वपूर्वां व्रतमध्यां हस्तिनाथप्रभोदिनीं श्रियं देवीमुपह्वये श्रीरमादेवी जुषदा हंसो अस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिहोपह्वये श्रियं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् यमानस्याः कौतुकदेवताः मन्त्रपठनं कुर्यात् पुरातनमन्त्रं जपित्वा तस्मिन् ओम नमो भगवते अनन्ताय सहस्रशीरुषाय सुगन्धक्षीरमुद्रान्नशालिने शेषभोगपर्यङ्काय गरुडवाहनाय वासुदेवाय नमः पीतवाससे सङ्कर्षणप्रद्युम्न अनिरुद्धाय शीर्षवराह नृसिंहवामन त्रिविक्रम राम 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 कृष्णवरप्रद नमोऽस्तु ते असुरदैत्यक्षराक्षसभूतप्रेतपिशाचिद्धयोगिनी ढागिनी ब्रह्मराक्षसविनायका पूतना देवती स्कन्धपुरोगमनक्षत्रग्रहान् अनांशमहाग्रहान् हन हन दह दह पच पच मद मद शप शप पादय पादय आख्यात आख्यात गृहाण गृहाण आविश आविश ध्वंसय ध्वंसय त्रासय त्रासय गृह्य गृह्य चक्रेण गदया वज्रेण भीष्मीकुरु सहस्र सर्वमुग्रप्रहरण बाहो जय जय विजय विजय अनन्तापराजित अप्रतिहत सहस्रनेत्र प्रज्वल प्रज्वल जलज्वल विश्वरूप मधुसूदन महापुरुष वैकुंठ नारायण पद्मनाभ ऋषिकेश सर्वभूतवशीकरण शङ्खचक्रगदाधर सर्वनाग प्रवर्धन सर्वदेव महेश्वर सर्वसुरोत्सादन सर्वग्रह निवारण सर्वयंत्र प्रबंधन सर्वदुःख प्रशमन सर्वज्वर विनाशन सर्वबंध विमोक्षण सर्वदुःस्वप्ननाशन सर्वभूता नमस्कृत सर्वभूताशरण जनार्दन नमोऽस्तु ते इति जप्त्वा अत यजमानस्याः रक्षासूत्राणि च पत्न्यात् ॐ बृहत्सामक्षत्रवृद्धवृष्णियं दृष्टुभौजशुभिदमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वाचेन सकलेन रक्षाः प्रकान्तेरमते पुंसां शकारं क्षेमेव च बीजाक्षरदेवेश शुद्धशौचादिविसर्जयेत् वनमाली गतिश
ईशांगी शंकी चक्री चनंदकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु ईशांगी शंकी चक्री चनंदकी श्रीमान नारायणो विष्णुः वासुदेवो अभिरक्षतु ईशार्की शंकी चक्रे चनंदके श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु मुकान्ते रमते पुंसां शकारं क्षेमये वचा भेजाक्षरदेवेश शूचशौचादि विसर्जयेत् सह आत्मप्रदक्षिण पूर्वक नमस्कारान् समर्पयामि आत्मप्रदक्षिण पूर्वक नमस्कारान् समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विरक्षन्ति प्रदक्षिणे पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवः राणीया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशना यत्कृतं तु मया देव अनेन यथा संकल्पिता भगवान् श्रीमन्नारायणः प्रीयताम् इत्यक्षतो చేతులు జోడించి చెప్పండి ఆవాహిత నూతన గృహేణ పుణ్యాహవాచన సమయే మంత్రలోపే క్రియాలోపే భక్తిలోపే ద్రవ్యలోపే శ్రద్ధాలోపే సకలలోప ప్రాయశ్చిత్తార్థం స్వామినః యథాశక్తి పూజనం అహం కరిష్యే दक्षिणमहं तुभ्यमहं सम्प्रदते नमः तुभ्यमहं सम्प्रदते नमः मंगल गृहं प्रोक्षयेत् येन देवाः पवित्रेण आत्मानं पुनदेशदा तेन सहस्रधारेण